विनायकशिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं काश्यपः पातु भ्रूयुग्मन्तु महोदरः नयने फालचन्द्रस्तु गजास्य स्थोष्टपल्लवौ जिह्वां पातु गजक्रीड चुबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणाधिपः स्कन्धौ पातु गजस्कन्धस्तने विघ्ननाशनः हृदयं गणनाथस्तु हेरम्भो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गजक्रीडो जानुजङ्घे ऊरू मङ्गलकीर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फो सदावतु क्षिप्रप्रसादनो बाहु पाणिह्यशास्त्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गाणि मयूरेशो विश्वव्यापी सदावतु आनुप्तमपि यत्स्थानं धूमकेतु सदावतु आमोदस्त्यग्रतुः पातु प्रमोदपृष्ठतोऽवतु प्रार्थ्यां रक्षतु बुद्धीश आग्नेयं सिद्धिदायक दक्षिणश्यामुमापुत्रो नैऋत्यान्तु गणेश्वरः प्रतीच्यां विघ्नहर्ता व्याद्वायव्यां गजकर्णकः कौबेर्यां निधिपः पातु ईशान्यामीशनन्दनः दिवात्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत् राक्षसासुरभेताळ ग्रहभूतापिशाचतः पाशाङ्कुशधरः पातु रजसत्त्वतमस्मृति ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च ध्यानं च गृहं दारान् सुतान् सखी सर्वायुधधरपौत्रान् मयूरेशो वतात् सदा कपिलो जाविकं पातु गजास्वान् विकटोऽवतु विनायकशिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं काश्यपः पातु भ्रूयुग्मन्तु महोदरः नयने फालचन्द्रस्तु गजास्य स्थोष्टपल्लवौ जिह्वां पातु गजक्रीड चुबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणाधिपः स्कन्धौ पातु गजस्कन्धस्तने विघ्ननाशनः हृदयं गणनाथस्तु
हेरम्भो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गजक्रीडो जानुजङ्घे ऊरू मङ्गलकीर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फो सदावतु क्षिप्रप्रसादनो बाहु पाणिह्यशास्त्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गाणि मयूरेशो विश्वव्यापी सदावतु आनुप्तमपि यत्स्थानं धूमकेतु सदावतु आमोदस्त्यग्रतु पातु प्रमोदपृष्ठतोऽवतु प्रार्थ्यां रक्षतु बुद्धीश आग्नेयं सिद्धिदायक दक्षिणश्यामुमापुत्रो नैऋत्यान्तु गणेश्वरः प्रतीच्यां विघ्नहर्ता व्याद्वायव्यां गजकर्णकः कौबेर्यां निधिपः पातु ईशान्यामीशनन्दनः दिवात्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत् राक्षसासुरभेताळ ग्रहभूतापिशाचतः पाशाङ्कुशधरः पातु रजसत्त्वतमस्मृति ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च ध्यानं च गृहं दारान् सुतान् सखी सर्वायुधधरपौत्रान् मयूरेशो वतात् सदा कपिलो जाविकं पातु गजास्वान् विकटोऽवतु विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं काश्यपः पातु भ्रूयुग्मन्तु महोदरः नयने फालचन्द्रस्तु गजास्य स्थोष्टपल्लवौ जिह्वां पातु गजक्रीड चुबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणाधिपः स्कन्धौ पातु गजस्कन्धस्तने विघ्ननाशनः हृदयं गणनाथस्तु हेरम्भो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गजक्रीडो जानुजङ्घे ऊरू मङ्गलकीर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फो सदावतु क्षिप्रप्रसादनो बाहु पाणिह्यशास्त्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गाणि मयूरेशो विश्वव्यापी सदावतु आनुप्तमपि यत्स्थानं धूमकेतु सदावतु आमोदस्त्यग्रतु पातु प्रमोदपृष्ठतोऽवतु
प्रार्थ्यां रक्षतु बुद्धीश आग्नेयं सिद्धिदायक दक्षिणश्यामुमापुत्रो नैऋत्यान्तु गणेश्वरः प्रतीच्यां विघ्नहर्ता व्याद्वायव्यां गजकर्णकः कौबेर्यां निधिपप्पातु ईशान्यामीशनन्दनः दिवात्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत् राक्षसासुरभेताळ ग्रहभूतापिशाचतः पाशाङ्कुशधरः पातु रजसत्त्वतमस्मृति ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च ध्यानं च गृहं दारान् सुतान् सखी सर्वायुधधरपौत्रान् मयूरेशो वतात् सदा कपिलो जाविकं पातु गजास्वान् विकटोऽवतु विनायकशिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं काश्यपः पातु भ्रूयुग्मन्तु महोदरः नयने फालचन्द्रस्तु गजास्य स्थोष्टपल्लवौ जिह्वां पातु गजक्रीड चुबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणाधिपः स्कन्धौ पातु गजस्कन्धस्तने विघ्ननाशनः हृदयं गणनाथस्तु हेरम्भो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गजक्रीडो जानुजङ्घे ऊरू मङ्गलकीर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फो सदावतु क्षिप्रप्रसादनो बाहु पाणिह्यशास्त्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गाणि मयूरेशो विश्वव्यापी सदावतु आनुप्तमपि यत्स्थानं धूमकेतु सदावतु आमोदस्त्यग्रतु पातु प्रमोदपृष्ठतोऽवतु प्रार्थ्यां रक्षतु बुद्धीश आग्नेयं सिद्धिदायक दक्षिणश्यामुमापुत्रो नैऋत्यान्तु गणेश्वरः प्रतीच्यां विघ्नहर्ता व्याद्वायव्यां गजकर्णकः कौबेर्यां निधिपप्पातु ईशान्यामीशनन्दनः दिवात्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत् राक्षसासुरभेताळ ग्रहभूतापिशाचतः पाशाङ्कुशधरः पातु रजसत्त्वतमस्मृति ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च ध्यानं च गृहं दारान् सुतान् सखी सर्वायुधधरपौत्रान्
मयूरेशो वतात् सदा कपिलो जाविकं पातु गजास्वान् विकटोऽवतु। विनायकशिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं काश्यपः पातु भ्रूयुग्मन्तु महोदरः नयने फालचन्द्रस्तु गजास्य स्थोष्टपल्लवौ जिह्वां पातु गजक्रीड चुबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणाधिपः स्कन्धौ पातु गजस्कन्धस्तने विघ्ननाशनः हृदयं गणनाथस्तु हेरम्भो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गजक्रीडो जानुजङ्घे ऊरू मङ्गलकीर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फो सदावतु क्षिप्रप्रसादनो बाहु पाणिह्यशास्त्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गाणि मयूरेशो विश्वव्यापी सदावतु आनुप्तमपि यत्स्थानं धूमकेतु सदावतु आमोदस्त्यग्रतु पातु प्रमोदपृष्ठतोऽवतु प्रार्थ्यां रक्षतु बुद्धीश आग्नेयं सिद्धिदायक दक्षिणश्यामुमापुत्रो नैऋत्यान्तु गणेश्वरः प्रतीच्यां विघ्नहर्ता व्याद्वायव्यां गजकर्णकः कौबेर्यां निधिपः पातु ईशान्यामीशनन्दनः दिवात्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत् राक्षसासुरभेताळ ग्रहभूतापिशाचतः पाशाङ्कुशधरः पातु रजसत्त्वतमस्मृति ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च ध्यानं च गृहं दारान् सुतान् सखी सर्वायुधधरपौत्रान् मयूरेशो वतात् सदा कपिलो जाविकं पातु गजास्वान् विकटोऽवतु।